इति श्री महाश्री पंचमकांजनेय स्वामी देवता ध्यानं समर्पयामि आवाहनं समर्पयामि आसनं समर्पयामि पादयो पाद्यं समर्पयामि ఒక చుక్క నీళ్ళు కలశం నీళ్ళు తీసుకో అందుకనే వచ్చి మామ కలశం నీళ్ళు पादयो पाद्यं समर्पयामि पादयो पाद्यं समर्पयामि हस्तयो अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि महाश्री पंचमकांजनेय स्वामी देवता यस्ते मन्योदित वज्रसायकः स ओजा पुष्यते विश्वमाशकर भाग्यानामानिर्दयायुधानास्करणानामास्तान् मन्दिरेन्द्रो मन्दिरेवासादेव मन्दिरवासारोणोजातेदाः मन्दिर विषायते मानुषीर्यापायो मन्यं तथात्मोदकाः अभिमन्यो तवस्तमीया तवासायुधाविदायतोनं अवित्रः